न स्त्री स्वातन्त्र्यमर्हतीत्यमुं मनुस्मृतौ विद्यमानं विवादास्पदं पद्यांशमादाय इयं चर्चा प्रवर्त्यते। स्त्रीणां स्वातन्त्र्यस्य अथवा स्वच्छन्दताया निषेधमाह मनुस्मृतिरिति विवादः। वस्तुतोऽयं प्रसङ्गः स्त्रीरक्षापरः न तु स्त्रीस्वातन्त्र्यपारतन्त्र्यादिविषयकः। प्रसिद्धाः न्यायाधीशाः किं बहुना संस्कृताध्यापकेषु अपि केचन अमुमेव वाचाटोपं कुर्वन्तो दृश्यन्ते। अयं विषयः तथा कैश्चित् क्रियमाणः संस्कृतभाषायास्तिरस्कारश्च परस्परं सम्बद्धौ। पिता रक्षति कौमारे भर्ता रक्षति यौवने रक्षन्ति स्थाविरे पुत्राः न स्त्री स्वातन्त्र्यमर्हति इत्यस्मात् श्लोकात् न स्त्री स्वातन्त्र्यमर्हति इति चतुर्थपादमात्रम् आदाय मनुस्त्रीणां स्वातन्त्र्यं निषेधति इति दुर्व्याख्यातारो व्याचख्युः। वस्तुतः स्वातन्त्र्यशब्दस्य प्रान्तीयभारतीयभाषासु स्वच्छन्दचारित्वरूपो योऽर्थो वर्तते तस्य प्रभावेन अयमपार्थः प्रसारित इव प्रतिभाति। श्लोकोऽयं स्त्रीरक्षाविषयकः न तु स्त्रीस्वातन्त्र्यपारतन्त्र्यादिविषयकः। बहोः कालादनुवर्तमानेयं दुर्व्याख्या अद्यापि बहुभिरनूद्यते इति दुःखावहो विषयः। विषयप्रवेशात् पूर्वमेतत् प्रतिज्ञायते यन्मनुस्मृतेः तदुक्तविषयाणां स्तुतौ निन्दायां वा न वयं प्रवर्तामहे। प्रत्युत सामान्येन शैक्षणिकविषयेषु अनुवर्तमानां मर्यादाम् आश्रित्य इयं चर्चा भविष्यति। केभ्यश्चित् संवत्सरेभ्यः पूर्वं डॉक्टर बाबासाहेब अम्बेड्कर् महाभागेन अनुचरैः सह मनुस्मृतेः निरासः कृतः अस्पृश्यताविषयम् अवलम्ब्य इति श्रूयते। ततोऽनन्तरं केभ्यश्चित् वर्षेभ्यः परं केरलदेशे स्त्रीणां स्वातन्त्र्यम् अथवा स्वच्छन्दतानिषेधमाह मनुस्मृतिरिति वदद्भिः कैश्चित् मनुस्मृतिरग्निसात् कृता। अयं विषयः कामपि कथां स्मरेति। केचन अन्धाः गजावलोकनार्थं प्रस्थिताः। एकैकशः गजस्य पादान् उदरदेशान् विषाणं तथा लाङ्गूलं च परिमार्ज्य गजस्तम्भ इव वर्तते इत्येकः, तथा नास्ति गजः पर्वत इव वर्तते इत्यन्यः, गजः कुन्दसदृशः इत्यपरः, अन्यस्तु मार्जनी इति च व्यपादिशन्। तद्वदिहापि संस्कृतभाषास्वरूपं सम्पूर्णं विषयं सन्दर्भं पौर्वापर्यञ्च अविगणय्य दुर्व्याख्यानाय प्रावर्तन्त। अतोऽस्य विषयस्य सम्यक् अवगमनाय अमुं श्लोकं पङ्क्तिशः पदशश्च विशकलयामः। अत्र पिता भर्ता तथा पुत्राः इत्येते यथाक्रमं कौमारयौवनवार्धक्येषु स्त्रियः संरक्षकाः वर्तन्ते। रक्षतीति क्रियापदं परिपालनरूपेऽर्थे वर्तते। तदेव तृतीयपङ्क्तौ रक्षन्तीति बहुवचने प्रयुक्तो दृश्यते, येन पुत्राः इत्यनेन समानवचनता सिद्ध्यति। स्त्रीपरिपालकेषु पिता भर्ता इत्येतौ एकवचने तथा पुत्राः इति बहुवचने च प्रयुक्तो दृश्यते। संस्कृतभाषायां समानधर्मवतां समूहस्य परामर्शः तद्वाचकशब्दस्य एकवचनेन क्रियते। अस्य जातौ एकवचनमिति व्यवहारः। यथा कृष्णो गजः, सर्वे गजाः कृष्णवर्णयुक्ता इत्यर्थः। एवमेव मधुरम् आम्रफलं, सर्वाण्याम्रफलानि मधुराणि इत्यर्थः। तद्वदिहापि पिता एवं भर्ता इत्येकवचनशब्दौ पितृभर्तृसामान्यवाचिनौ, किन्तु पुत्राः इत्येतत् बहुवचने प्रयुक्तम्। अस्य बहुवचनप्रयोगस्य लक्ष्यम् अन्यत् किञ्चित् विद्यते। किं तदिति चेत् अत्र पुमान् स्त्रिया इति सूत्रानुसारं स्त्रीलिङ्गपुल्लिङ्गपदयोरेकशेषसमासे विवक्षिते पुल्लिङ्गपदम् अवशिष्यते। यथा माता च पिता च पितरौ, तद्वदिहापि पुत्राश्च पुत्र्यश्च तेषां समाहारः पुत्राः इति सिद्ध्यति। अर्थात् अपत्यसामान्यग्रहणरूपं प्रयोजनं सिद्ध्यति। नाम पुत्रीणां पुत्राणां च समानरूपेण स्वमातृपरिपालनविषये दायित्वं वर्तते इत्यर्थः। कारकाणि सर्वाण्यपि क्रियायामन्वयं प्राप्नुवन्ति। सामान्यतः
वाक्ये एकमेव क्रियापदं वर्तते, किन्तु अत्र रक्षत्यर्हति द्वे वर्तमानकालिकक्रिये। वर्तमानकालस्तावन् न केवलं क्रियायाः प्रारब्धापरिसमाप्तत्वरूपं वर्तमानकालिकत्वं प्रदर्शयितुम् अपि तु क्रियागतानाम् अन्येषां विशेषांशानां प्रदर्शनार्थं चोपयुज्यते। प्रकृते धातुसम्बन्धे प्रत्ययाः इति सूत्रेण उक्तार्थादन्यत्रापि धातूनां प्रयोगः अनुमतः यदि धात्वर्थयोः परस्परसम्बन्धो विद्यते। कोऽयं धातुसम्बन्धोऽत्र इति चेत् रक्षत्यर्हत्योरत्र समानविषयकत्वरूपसम्बन्धः। एतेन प्रकृतसूत्रबलेन रक्षतिः लोट् लकारस्य रक्षतु इत्यस्य अर्थम् अथवा लिङ् लकारस्य रक्षेत् इत्यस्य अर्थं वा लभते। अर्हतिस्तु यथापूर्वं वर्तमाने लटि एव तिष्ठति। एवं च पिता कुमार्या रक्षणं कुर्यात् अथवा कौमारावस्थायां पिता तस्या रक्षणं करोतु इत्यर्थः। एवम् अग्रेपि यौवने भर्ता वार्धके पुत्राश्च तद्रक्षां कुर्वन्ति इत्यर्थः। अतः न स्त्री स्वातन्त्र्यमर्हति इति शेषः पूरणीयः। नाम आत्मरक्षार्थं स्त्री स्वयं न प्रयतेत इत्यर्थः। अये कथं न स्त्री स्वातन्त्र्यमर्हति इत्यस्य आत्मरक्षार्थं स्त्री स्वयं न प्रयतेत इत्यर्थः उपपद्यते इति चेत् स्त्रीशब्दोऽत्र जातिवाची। यथा प्राक् पितृभर्तृपदयोः जातावेकवचनप्रयोगो दृष्टस्तद्वदिहापि स्त्रीशब्दस्त्रीसामान्यवाची। स्वातन्त्र्यशब्दः स्वप्राधान्यपरः। स्वरक्षाविषये स्त्री स्वप्राधान्यं नार्हति इत्यर्थः। एतत् किं? कथं पुनः स्वातन्त्र्यशब्दस्य प्राधान्यमर्थः? यद्यपि सामान्यतोऽस्य स्वातन्त्र्यशब्दस्य स्वाच्छन्द्यं स्वैरता अयन्द्रितत्वमर्थः, तथापि अनेकार्थकाः खलु धातवः। नाम इतोऽप्यन्ये अर्था भवितुमर्हन्ति इत्यर्थः। यद्यप्यन्यास्वपि भाषा स्वयं विशेषो वर्तते, तथापि संस्कृतविषयेऽयं विषयः प्राधान्यमर्हति। यज्ञानेन विना शास्त्रीयाणां पदानां प्रयोगः अर्थनिर्धारणञ्च न सुशकम्। स्वातन्त्र्यशब्दे स्व एवं तन्त्र इत्येतौ द्वावंशौ स्तः। स्वशब्द आत्मीयवाची स्वात्मानं परामृशति यथा वा स्ववस्तूनि। तन्त्रशब्दस्य प्रकृते प्राधान्यम् अथवा प्रयत्नमित्यर्थः। स्वार्थः प्रयत्न इति। अमरकोशे तन्त्रशब्दस्य बहवो अर्थाः वर्णिताः वर्तन्ते। यथा तन्त्रं प्रधाने सिद्धान्ते सूत्रवाये परिच्छदे इति। एतेषु अर्थेषु प्रकृते स्वतन्त्रशब्दस्य सान्दर्भिको युक्ततमोऽर्थो भवति प्राधान्यम्। कुत्र विषये प्राधान्यमित्युक्तौ स्वरक्षाविषये स्वप्राधान्यमित्यर्थः। स्वातन्त्र्यं नाम सा अवस्था यस्याम् आत्मरक्षार्थं स्वयं उद्यतेत तन्नार्हति अथवा तस्यां दयनीयावस्थायां स्त्री न पतेत् इत्यर्थः। एवं चैतावता स्वातन्त्र्यशब्दस्य प्रासङ्गिकोऽर्थो अभिहितो भवति इति मन्महे। तथैव मनुस्मृतौ अन्यश्लोको वर्तते यस्मिन् अस्वतन्त्रशब्दः प्रयुक्तो दृश्यते। यथा अस्वतन्त्राः स्त्रियः कार्याः पुरुषैः स्वैर्दिवानिशं विषयेषु च सज्जन्त्यः संस्थाप्य आत्मनो वशे। अत्र अस्वतन्त्रशब्दस्य बन्धनरूपं पारतन्त्र्यं नार्थः, प्रत्युत निरन्तरपरिरक्षाप्रदेया इति गम्यते। स्वपुरुषैः इत्युपरिष्टादुक्तमिहाप्यनुवर्तनीयं। पिता भ्राता भर्ता इत्यादयः स्वपुरुषाः। पुरुषाः स्वस्त्रियं रक्षेयुरिति नोच्यते, यतोहि पुरुषस्य चयनावकाशः स्त्रीषु निक्षिप्तोऽभूत्। अतः तादृशानां प्रयोगाणां सान्दर्भिकार्थावगत्यै श्रद्धा अत्यन्तमपेक्षते। अत एव यदि काचिन् महिला आत्मरक्षार्थम् अहं शक्ता अस्मि पुरुषसाह्यं विनयति वदेत् तर्हि स विषयः अन्यः। अत्र तावत् यस्मिन् काले स्वपुरुषाः स्वरक्षां कुर्युरिति स्त्रीभिराग्रहः कृतः तस्मिन् काले स्मृतौ एवमुक्तं। तदस्माकं चर्चाविषयः। वस्तुतः प्रतिपदं मनुस्मृति स्त्रीप्रशंसां करोति। यथा पितृभिर्भ्रातृभिश्चैताः पतिभिर्देवरैस्तथा पूज्या भूषयितव्याश्च बहुकल्याणमीप्सुभिः
इति प्रतिपितरं भ्रातरं देवरं चोद्बोधयति स्मृतिः। एवं यत्र समाजे स्त्रीणाम् आदरो भवति तस्य समाजस्य प्रशंसां तथा तासां तिरस्कारे परिणतिं च सूचयति। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः, यत्रैतास्तु न पूज्यन्ते सर्वास्तत्राफलाः क्रियाः इति। तथैव यस्मिन् कुटुम्बे अथवा परिवारे पुत्र्यो भार्याः जामयश्च शोचन्ति तं परिवारं विनाशोन्मुखं परिवार्य यत्रैताः सुखमेधन्ते तं च परिवारं स्तौति। यथा शोचन्ति जामयो यत्र विनश्यत्याशु तत्कुलं न शोचन्ति तु यत्रैताः वर्धते तद्धि सर्वदा इति। स्त्रीषु अरक्षितासु द्वयोः कुलयोः शोक इति वदति। सूक्ष्मेभ्योऽपि प्रसङ्गेभ्यः स्त्रियो रक्ष्या विशेषतः द्वयोः कुलयोः शोकमावहेयुररक्षिताः इति। भार्यारक्षणार्थं यावच्छक्ति यतेत इत्युपदिशति मनुस्मृतिः। यतो हि तस्यां रक्षितायां सर्वे रक्षिता भवन्ति। स्वां प्रसूतिं चरित्रं च कुलमात्मानमेव च स्वं च धर्मं प्रयत्नेन जायां रक्षन् हि रक्षति। मनुस्मृतेः काले भारतीयानां पुत्रसदृशः अमूल्यः निधिः न वर्तत। तत्रापि पुत्री देवी समाना परिगण्यते स्म। मनुस्मृतिसम्बद्धोऽयं चर्चाविषयः। एवं संस्कृतभाषायां निन्दा च परस्परं सम्बद्धौ। संस्कृतं मृतमिति मुख्य आक्षेपः। येन अस्माकं सम्बन्धो नास्ति तेन तन्मृतमिति कल्पना हास्यास्पदं। संस्कृतं पक्षपाती इत्यन्य आक्षेपः। अन्धोऽयमप्याशयः। यतो हि वस्तुतः भारतीयसंस्कृतौ महतां ज्ञानिनां च महान् आदरः प्रदत्तः। संस्कृतवाङ्मये नानाप्रकारैः सामाजिकैः योगदानं कृतं, किन्तु तेषाम् अवगत्यै संस्कृतभाषाया अवगमः सुतरामपेक्षितः। अन्यश्च आक्षेपः संस्कृतम् अत्यन्तं शास्त्रीयं सामान्यजनैः दुरवगाहमिति। वस्तुतः भाषायाः शास्त्रीयता अविनाशित्वं च स्तुत्यर्हं महत्त्वं खलु। वस्तुतो मनुस्मृतिः धर्म्यान् कृत्याकृत्यांश्च विषयान् प्रतिपादयति। एताश्च स्मृतयः कालानुसारिण्यः परिवर्तिनिसमाजे परिवर्तन्ते यत् स्मृतिः स्वयं ब्रूते। स्मृतयो बहुरूपाश्च दृष्टादृष्टप्रयोजनाः इति भर्तृहरिरप्याः। अत एव 28 स्मृतयः प्रकृताः, येषु मनुस्मृतिरन्यतमा। एवं च अनया दृष्ट्या मनुस्मृतिरधुना न व्यवहारयोग्या, अथापि न मनुस्मृतिस्तिरस्कारमर्हति। यतो हि अस्यां कृतौ प्राचीनभारतीयसामाजिकव्यवस्थायाः संस्कृतेः धार्मिकानां कृत्याकृत्यविषयाणां मनोविज्ञानविषयाणाञ्च अनेके अंशाः उपलभ्यन्ते। अन्यच्च अयं संस्कृतभाषानिबद्धो ग्रन्थः, यस्य अध्ययनेन भाषाशास्त्रविषयकतत्त्वाधिगमोऽपि सुकरो भविष्यति।